मैं आपका हार्दिक स्वागत और अभिनंदन करता हूं। जैसी इस कार्यक्रम की परंपरा रही है, आज के मुख्य श्रोता से मैं आज के मुख्य वक्ता से मैं आपका परिचय कराना चाहता हूं। आदरणीय त्रिविक्रम दास जी, जो कि यूक्रेन देश से हैं और संस्कृत के अध्यापक हैं। आदरणीय है त्रिविक्रम दास महोदय, अहम भवतां रेडियो ग्रामोदय माध्यमेन संचालिते कार्यक्रमे जयतु संस्कृतं जयतु भारतम् इत्यस्मिन् कार्यक्रमे भवतां स्वागतं व्यवहरामि। आदरणीय महोदय, सर्वप्रथमं मम प्रश्नः भविष्यति, यतोहि विशेषतः भारतवर्षे दरीदृश्यते जनानाम् अभिरुचिः संस्कृतं प्रति तादृशी न अस्ति। तर्हि भवताम् अभिरुचि संस्कृतं प्रति कथं जागरिता, कथं संस्कृते भवतां तत्र प्रेमः अभवत्? आदरणीय त्रिविक्रम दासः। प्रणमामि सादरं। मम ध्वनिः श्रूयते वा? आं, श्रूयते। मम ध्वनिः श्रूयते। अहम् अत्र अस्मिन् यन्त्रे प्रथमवारमेव आगतवान्। पूर्वं प्रयोगः न कृतः, अत एव किञ्चित् संशयः आसीत् पूर्वम्। अस्तु, सर्वप्रथमं सर्वेभ्यः श्रोतृभ्यः दर्शकेभ्यः मम नतयो सन्तु। अतीव धन्यः अहं यत् भवद्भिः अत्र आमन्त्रिताः अभवम्। किम् आम्, तत् सत्यं, यतोहि यद्यपि भारतं तु एव भारते एव संस्कृतभाषा इति प्रायः केन्द्रं, भारतमेव सर्वविश्वे केन्द्रं। तत् भारतदेशात् एव संस्कृतभाषायाः प्रायः किं नाम वितरणम् अभवत् सर्वेषु देशेषु। आम्, परन्तु इदानीं तु आधुनिककाले एतादृशी परिस्थितिः वयम् अवलोकयामः, यत् बहवः तु यद्यपि भारतीयाः जनाः, किन्तु तेषां वयं अभिरुचिं द्रष्टुं न शक्नुमः एव संस्कृतिं प्रति। एतत् बहु कष्टं। एतादृशा परिस्थितिर्बहु कष्टा। परन्तु अहम् इतोपि वक्तुम् इच्छामि यत् ये काचन संस्था, संस्कृतप्रचार संस्था वर्तते, यद्यपि संस्कृतभारती वर्तते, अतीव प्रसिद्धा संस्था। तेषां यत् कृतं तत् प्रायः कदापि पूरितं न शक्यते। तैः यत् संस्कृतकार्यं कृतं तत् अत्यन्तं महान् एव। अत एव ते यदि स्व योगदानं न अकुर्वन्, इदानीं तु चिन्तयामि। आदरणीय महोदय, अहं स्वकीयां हिंदी भाषायां मम श्रोतृभ्यः एकवारं श्रावयामि। आदरणीय त्रिविक्रम दास जी यूक्रेन से हैं और वो बता रहे हैं कि जो संस्कृत की स्थिति है वो भारत में अच्छी होनी चाहिए, और भारत ही वो एक ऐसा देश है जिसने जो संस्कृत का केंद्र रहा है। त्रिविक्रम दास महोदय, संस्कृतं भवान् तत्र अन्तर्जाल माध्यमेन जनानां कृते पाठयन्ति। तर्हि भवतां ये शिष्याः सन्ति ते यूक्रेन देशीयाः सन्ति अथवा अन्य देशेभ्यः अपि ऑनलाइन माध्यमेन भवान् पाठयन्ति? आम्, अस्तु। ये शिष्याः सन्ति
ते के वास्तव्याः। आहा आहा आमां क्षम्यताम्, अहं पूर्वप्रश्नं किञ्चित् दीर्घं कृतवान्। भवान् वदतु कः समय अवधिः कीदृश कुत्र वर्तते इति कृपया मह्यं वदतु। अस्तु, तर्हि यत् पृष्टं वदामि। मम शिष्यः प्रायः रूस् भाषिणः वर्तते, ये रूस् अस्माकं मातृभाषा व्यवहारिणः वर्तन्ते, ते एव प्रायः मम शिष्याः भवन्ति, अभूवन् च। अत एव प्रायः न केवलं मम देशे, यूक्रेन् देशे ते निवसन्ति, परन्तु रूस् देशे निवसन्ति, केचन इस्रायल् देशे निवसन्ति, केचन इटालिया देशे निवसन्ति, परन्तु ते सर्वे रूस् भाषिणः। अत एव प्रायः किं वक्तुम् इच्छामि, यत् रूस् भाषिणः सर्वदेशेषु वर्तन्ते एव। रूस् आदरणीय त्रिविक्रम दास महोदय, भवताम् उत्तरं सम्पूर्णं जातं। भवन्तः उक्तवन्तः यत् भवतां ये शिष्याः सन्ति ते रूस्वासिनः अपि इज्रायल् वासिनः अपि सन्ति। अस्माकं क्षम्यतां वदामि, केवलं रूस् भाषिणः जनाः, परन्तु ते निवसन्ति भिन्नेषु देशेषु, भिन्नेषु स्थानेषु तेषां निवासः। प्रायशः रूसवासिनः, परञ्च ते ये प्रायशः रूस्तः गत्वा अन्येषु देशेषु निवसन्ति, ते अपि भवतां शिष्याः सन्ति। आम्, परन्तु रूस् क्षम्यताम्, एकं तत्र दोषं मया उक्तं। यूक्रेन्, अहं तु यूक्रेन् देशे मम जन्म अभवत्। अहं तु अपि यूक्रेनियन्, परन्तु यूक्रेन् देशे बहवः रूस् भाषिणः वर्तन्ते, परन्तु अस्माकं वर्तते मातृभाषा यूक्रेन् भाषा। तत् इदानीम् इतोपि एषः अंशः अतीव प्रमुखः, यतोहि इदानीम् अस्माकं युद्धं प्रवर्तते रूस् देशं प्रति, रूस् देशसैनिकानां प्रति। अत एव एषः अंशः इदानीं तु अत्यन्तं प्रमुखः। अहं यूक्रेन् देशीयः, मम शिष्याः, अहं रूस् भाषा व्यवहारं प्रायः करोमि, परन्तु यूक्रेन् भाषामपि जानामि। मम शिष्याः तु अपि तदृशाः भवन्ति, ये यूक्रेन् देशीयाः, ये रूस् देशतः शिष्याः, ते रूस् भाषया व्यवहारं कुर्वन्ति इति। आदरणीय त्रिविक्रम दास महोदय, एका पिपरीक्षा वर्तते। तत्र संस्कृत शिक्षणं भवतां कुत्र जातं? किं भवन्तः भारतवर्षम् आगत्य संस्कृतस्य शिक्षां प्राप्तवन्तः अथवा ऑनलाइन माध्यमेन एव तत्र शिक्षितवन्तः? मम न, प्रायः आरम्भः जाता केवलं संस्कृत किं नाम, अन्तर्जालस्य माध्यमेन ये संस्कृतपाठ्यक्रमाः वर्तन्ते, ये कोर्स् वर्तन्ते इत्यादि, तैः दर्शनेन प्रायः आरम्भः जातः, परन्तु किञ्चित् अनन्तरं मया भारतम् आगामि नैकवारं मया गतं भारतं। तत्र अपि कश्चिद्भिः विद्वांसैः मम सम्मेलनम् अभवत्। तेनैव संस्कृतं प्रति अभिरुचि इतोपि वर्धिता अभूत्। आदरणीय त्रिविक्रम दास महोदय, अस्माकं कार्यक्रमे अस्माभिः सह प्रीति आर्या महाभागिनी अस्ति। ताः अपि एकस्मिन् संस्कृत महाविद्यालये पाठयन्ति। अहं निवेदयामि तां यत् तत्र त्रिविक्रम दास महोदयस्य स्वागतार्थं
यतोहि स्वागतं मध्येपि भवितुम् अर्हति। संस्कृतस्य गीतं तत्र प्रस्तौतिं यदि ते ददति ताः ददति तर्हि अस्माकं कृते सौभाग्यस्य विषयः भविष्यति। प्रीति आर्या संस्कृत माध्यमेन गीतं भवेत्। प्रीति आर्या यतोहि त्रिविक्रम दास महोदय संस्कृतम् एव अवगच्छन्ति, न हिंदी भाषां न च अन्य भाषां। सत्यं सत्यम्। अस्तु महोदय, सर्वेभ्यो नमः। अद्य अस्माकं सौभाग्यम् अस्ति यत् अस्माकं कार्यक्रमे जर्मनीतः यूक्रेनतः यूक्रेनतः त्रिविक्रमदास महोदय आगतवन्तः। अत्यधिकं हार्दिक स्वागतम् अभिनन्दनं च करोमि अहं कार्यक्रमस्य पक्षतः। संस्कृत भाषा एका सरला भाषा तु अस्ति, व्याकरण संबंधी दोषादि रहिता, व्यवस्थित क्रियाकारक विभाग समन्विता या भाषा स संस्कृत भाषेति कथ्यते इति सर्वे जानन्ति। तो एकं गीतम् अहं प्रस्तौमि, यतोहि महोदय संस्कृत भाषा एव जानन्ति, अवगच्छन्ति, अतएव अहं संस्कृत माध्यमेन एकं गीतं प्रस्तौमि। अन्यथा मम इच्छा आसीत् यत् महोदय स्कोन् सम्प्रदायस्य अनुयायी अस्ति यत् मया प्रतीता, तो अहं कृष्णस्य एकं भजनस्य प्रस्तौमि, परञ्च इदानीम् अहं संस्कृतमेव एकं गीतं प्रस्तौमि। क्षम्यताम्, अहम् इस्कोन् न अनुयायी, परन्तु अन्या संस्था, गौडीय संस्था अपि, गौडीय वैष्णव संस्था, गौडीय मठ। अस्तु। संस्कृतं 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 दर्शनं जीवनं संस्कृतं संस्कृतं दर्शनं जीवनं संस्कृतं संस्कृति संस्कृतं धर्म वै संस्कृतं मे प्रियं संस्कृतं ते प्रियं संस्कृतं मे प्रियं संस्कृतं ते प्रियं संस्कृतं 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 पावनं ज्ञानदं संस्कृतं संस्कृतं पावनं ज्ञानदं संस्कृतं विश्वबन्धुत्वभावान्वितं संस्कृतं संस्कृतं रक्षकं पुण्यतं संस्कृतं मे प्रियं संस्कृतं ते प्रियं संस्कृतं मे प्रियं संस्कृतं ते प्रियं संस्कृतं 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 दोषसंहारकं प्रेम संचारकं दोषसंहारकं प्रेम संचारकं संस्कृतं वर्धते भो सखे सांख्ययं वेद वेद्यादिभिर्भूषितं संस्कृतं मे प्रियं
संस्कृतं ते प्रियं संस्कृतं मे प्रियं संस्कृतं ते प्रियं संस्कृतं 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 दर्शनं जीवनं संस्कृतं मे प्रियं संस्कृतं ते प्रियं संस्कृतं मे प्रियं संस्कृतं ते प्रियं संस्कृतम् इतोपि व्यासभासादिभिर्भासितं संस्कृतं व्यासभासादिभिर्भासितं संस्कृतं पाणिनिमुनिवरैः शासितं संस्कृतं संस्कृतं केवलं सर्वभाषात्मकं मे प्रियं संस्कृतं ते प्रियं संस्कृतं मे प्रियं संस्कृतं ते प्रियं संस्कृतं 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 संस्कृतम् अत्यन्तं धन्यवादः। अतीव मधुरम्, अतीव मधुरध्वनि भवदीया, सुन्दरम् अनुगृहीता वयं सर्वे। धन्यवादः अत्यन्तः। आदरणीय त्रिविक्रम दास महोदय, अहं तत्र प्रीति आर्या महाभागिनीं धन्यवादं प्रस्तौमि, यतोहि प्रायशः अस्माकं कार्यक्रमे एताः एव वर्तन्ते ये प्रायशः गीतं तत्र गायन्ति। आदरणीय त्रिविक्रम दास महोदयः अस्माकं देशस्य प्रधानमन्त्री श्री नरेन्द्र मोदी, तेषाम् अभिरुचि संस्कृतं प्रति अत्यधिका अस्ति। तो हि प्रायशः ये यदा अपि कम् अपि अन्य देशं गच्छन्ति तर्हि तत्र गत्वा स्तोत्रस्य संस्कृतश्लोकानां पाठमपि कुर्वन्ति। यदा प्रीति आर्या गीतवती तथैव मया तत्र भवतां फेसबुक पृष्ठमाध्यमेन ज्ञातं यत् भवन्तः अपि श्लोकरचनायां पारङ्गताः सन्ति, स्वयमेव श्लोकस्य रचनां कर्तुम् अर्हन्ति। अनेके श्लोकाः अपि मया तत्र दृष्टाः भवता लिखिताः सन्ति ये फेसबुक पृष्ठे। तर्हि अहं वाञ्छामि यत् भवन्तः ये श्लोकाः गेयाः सन्ति, यान् श्लोकान् भवान् तत्र गायने समर्थाः सन्ति, तर्हि तेषां गायनं यदि अस्मिन् कार्यक्रमे भविष्यति, रेडियो ग्रामोदस्य श्रोतॄणां कृते उत्साहवर्धनं भविष्यति एतत् कार्यम्। आदरणीय त्रिविक्रम दास महोदय, अहं किञ्चित् स्पष्टीकरोमि। भवान् वञ्चन्ति यत् इदानीम् अहं स्वरचितान् श्लोकान् गानं कृतवान्। स्वकीय श्लोकम् अथवा ये श्लोकाः भवतः पठिताः सन्ति, ये अभिरुचिकराः सन्ति भवतां कृते, तान् अपि गायने समर्थाः भवन्तः। अहं चिन्तयामि वरं भवेत् यदि अहं श्रीमद्भागवत पुराण अन्तर्गताः केचन श्लोकाः पठयामि, श्रावयामि। तत् प्रायः मम अत्यन्तं प्रियाः वर्तन्ते। श्रीमद्भागवत दशमस्कन्धस्य 39 अध्यायः। तत्र गोपीगीतं प्रायः गोपीगीतम् अन्याः गीताः अपि तत्र वर्तन्ते। तत्
श्रावयितुमिच्छामि। जयचितेऽधिकं जन्मना व्रजा श्रायत इञ्जिरा शाश्वदत्र हि दैतदृश्यतां जिक्षुतावकाश त्वयिद्रितासवास त्वां विचिन्वते शरदुदाशये साधुजातसात् सरसिजोदरा श्रीमुषादृशा सुरतनाथते शुल्कदासिका वरदनिघ्नतो नेह किं वधा विषजलाप्ययात् व्यालराक्षसात् वर्षमरुतात् वैद्युतानलात् वृषमयात्मजात् विश्वतो भयात् ऋषभते वयं रक्षितामुः न खलु गोपिका नन्दनो भवान् अखिलदेहिनाम् अन्तरात्मदृक् विखनसार्थितो विश्वगुप्तये सकौदेयिवान् सात्वतां कुले विरचिता भयं वृष्णिधूर्यते चरणमीयुषं संसृतेर्भयात् करसरोरुहं कान्तकामदं शिरसि देहिनः श्रीकराग्रहम्। अस्तु, चिन्तयामि पर्याप्तम्। अतीव सुंदरम, धन्यवादाः त्रिविक्रमदास महोदय। आदरणीयः त्रिविक्रमदास महोदय, संस्कृत भाषायाम् अनेकाः सूक्तयः भवन्ति। प्रायशः संस्कृतस्य यत् साहित्यम् अस्ति तत्र पद्ये अथवा गद्ये अनेकाः सूक्तयः उपलब्धाः भवन्ति। तर्हि यत्र यावत् अहं जानामि भवन्तः अपि सूक्तिविषये पठितवन्तः। एका अपि सूक्ति सम्पूर्णजीवनस्य मार्गदर्शनकरणे समर्था वर्तते। यथा आत्मवत्सरो भूतेषु यः पश्यति स पश्यति, अन्येपि अधिकस्य अधिकं फलम्, शरीरम् आद्यं खलु धर्म साधनम्। तर्हि भवान् अपि श्रावयतु सूक्ति विषये। यदि भवन्तः जानन्ति, न जानन्ति कापि वार्ता नास्ति, यदि जानन्ति कापि सूक्ति तर्हि रेडियो ग्रामोदस्य श्रोतॄणां कृते श्रावयन्तु। आम्, बहवः सूक्तयः ज्ञायते, परन्तु इदानीं शीघ्रं प्रायः स्पष्टम् आयाति न वा न जानामि, परन्तु तदा यावत् प्रीति आर्या श्रावयति तदा यावत् भवान् एकवारं स्मरणं करोतु। अवश्यम् अवश्यम्। आम्, प्रीति आर्या, भवती एकवारं कामपि सूक्तिं
एक आम श्लोकम वा धैर्यं यस्य पिता क्षमा च जननी शान्तिश्चिरं गेहिनी सत्यं मित्रमिदं दया च भगिनी भ्राता मनः संयम शय्या भूमितलं दिशोऽपि वसनं ज्ञानामृतं भोजनं ये ते यस्य कुटुम्बिनो वद सखे कस्माद् भयं योगिनः कस्माद् भयं योगिनः। अर्थात धैर्य ही जिसका पिता है और क्षमा जिसकी जननी है, शांति चिरम गेहिनी शांति ही जिसकी पत्नी है, और सत्यम मित्रम इदम दया च भगिनी सत्य जिसका मित्र है और दया जिसकी बहन है। भ्राता मनः संयम और मन का संयम ही जिसका भ्राता है, भाई है। शय्या भूमि तलम दिशोपि वसनम और शय्या रूपी भूमि रूपी शय्या ही मतलब जिसकी शय्या है भूमि ही, और दिशोपि वसनम दिशाएं ही जिसके वस्त्र हैं। ज्ञान अमृतम भोजनम और ज्ञान रूपी अमृत जिसका भोजन है। ये ते यस्य कुटुम्बिनो वद सखे कस्मात् भयम योगिन। भला उस योगी को किस प्रकार का भय किसी से भी हो सकता है। तो बड़ा ही उत्तम भाव हमारे संस्कृत श्लोकों में छिपा रहता है। यदि हम इन पर आचरण करें तो हमारा जीवन कुंदन बन सकता है और समाज को भी एक नई दिशा में प्रदान कर सकते हैं। जी धन्यवादः प्रीति आर्या। अधुना त्रिविक्रम दास महाभागाः प्रार्थ्यन्ते यत् ते अपि स्वकीयं प्रस्तुतिम् एकवारं ददातु। एकम् अपि सुन्दरं श्लोकं ह्यः अथवा परह्यः मया प्राप्तः श्लोकः तत् महाभारत अन्तर्गत शान्तिपर्वे शकुनीनाम् शकुनीनाम् इवाकाशे मत्स्यानाम् इव चोदके पदं यथा न दृश्यन्ते तथा ज्ञानविदं गतिः। इत्युक्ते यथा पक्षिणां वयं कथां ते चरन्ति तेषां पदाः नास्ति प्रायः न सन्ति पदाः अतएव कथां ते चरन्ति वयं प्रायः द्रष्टुं न शक्नुमः। तथापि सदृशः उदाहरणं प्रदीयते मत्स्याः कथां जीवने जले सञ्चारं कुर्वन्ति इति अपि तेषां गतिः प्रायः न दृश्यते कथां केन प्रकारेण। तथैव वदति प्रायः युधिष्ठिरः चिन्तयामि सः वदति तथैव ज्ञानविदां गतिः न दृश्यन्ते बुद्धिमन्तं विद्वांसं गतयो कृत्याः प्रायः सामान्यजनानां कृते सम्यक् न अवगन्तुं शक्यन्ते इति। धन्यवादाः त्रिविक्रम दास महोदयः। अस्माकं कार्यक्रमः अवसानं प्रति गच्छति। तर्हि अवसानात् पूर्वमेव मम प्रश्नः अस्ति भारतीयानां कृते विशेषतः ये प्रायशः संस्कृत विषये अत्यधिकं न जानन्ति स्वकीयम् अनुभवम् एकवारं भवन्तः तत्र ददातु यत् ये प्रायशः संस्कृतं पठन्ति ये संस्कृतं न पठन्ति तयोः मध्ये कः भेदः। यदि ते संस्कृतं पठिष्यन्ति तर्हि के तत्र परिवर्तनाः भवितुम् अर्हन्ति। संस्कृत पठनेन के परिवर्तनाः भवितुम् अर्हन्ति एतस्मिन् विषये रेडियो ग्रामोदयस्य श्रोतॄन् एकवारं बोधयन्तु। आदरणीयः त्रिविक्रम दास महोदय। अस्तु, इदानीम् एकं न्यायं
अतीव प्रसिद्धं मम स्मृतिपथे न्याय एका आगता तत्र प्रायः जनाः उच्यन्ते इदानीं वदामि यत् ये जनाः संस्कृतं पठन्ति अध्ययन्ति अपि च ये न पठन्ति तेषां कः भेदः यथा कश्चनः निर्धनः सः एकस्मिन् तस्य गृहे एकं पेटिका वर्तते अथवा एकम् आसन्दं वर्तते परन्तु तस्य आसन्दस्य अधः एकं धनं भूमि किं नाम भूमेः अन्तः निहितं परन्तु सः न जानाति सः एव वदति किं करोमि मम धनं नास्ति अहं निर्धनः प्रायः किमपि नास्ति परन्तु सः न जानाति यत् तस्य मातापितरौ उदाहरणार्थं मातापितरौ तद्धनं स्थितवन्तः किं नाम तत्र तैः स्थापितं धनम् इति परन्तु सः न जानाति अत एव यः संस्कृतं जानाति सः तद् धनम् अन्वेष्टुं शक्नोति एव यत् सः निर्धनः यदि सः अन्वेषणं कुर्यात् सः अवश्यं प्राप्नोति अथवा प्राप्स्यति तद् धनं तथैव यः संस्कृतं पठनमार्गम् आरम्भं करोति संस्कृताध्ययनमार्गम् आरम्भं कुर्यात् चेत् सः अतीव महत् सम्पत् प्राप्स्यति इति मम मनसि वर्तते परन्तु यः न पठति सः तत् धनं तस्य निकटे वर्तते परन्तु सः अविज्ञाय स्वजीवनम् इतोपि अग्रे किञ्चित् दुःखेन एव करिष्यति अत एव विशेषतः अस्तु धन्यवादः आपने जो कहा मैं वो श्रोताओं के लिए बताना चाहूंगा कि जो संस्कृत पढ़ता है वो अपना उद्धार स्वयं कर लेता है उद्धरेत आत्माना आत्मानम न आत्मानम अवसादयेत् विक्रमदास महोदयः प्रीति आर्या तत्र कार्यक्रम आगत्य कार्यक्रमस्य शोभावर्धिता अहं वाञ्छामि अस्माकं तत्र आगामी कार्यक्रमेषु अपि भवत्याः च उपस्थिति सर्वदा भविष्यति अस्माभिः सह धन्यवादाः कार्यक्रमस्य अवसानं कुर्मः जयतु संस्कृतं जयतु भारतम् धन्यवादः प्रणमामि जयतु संस्कृतं जयतु भारतम् अत्यन्तं धन्यवादः सर्वेभ्यो नमो नमः धन्यवादः प्रणमामि सादरं सर्वेभ्यः वाह जी वाह त्रिविक्रम दास जी बड़ा आनंद आया इदानीं समाप्तं रेकॉर्ड समाप्तम् अस्तु आनन्दः आगतः अद्य क्षम्यताम् अहं किञ्चित् तादृशेषु कार्यक्रमेषु अहं प्रायः प्रथमवारम् आगतवान् एव समय अवधिं किञ्चित् सम्यक् पालयितुं आगामी कार्यक्रमेषु भवताम् उपस्थितिः गरिमा भविष्यति आगामी कार्यक्रमेषु भवतां वाणी अपि स्पष्टा भविष्यति यतोहि प्रथमवारम् आगतवान् भवान् एव उक्तवन्तः धन्यवादः अस्तु धन्यवादः प्रीत्यार्या महाभगिनी नमो नमः नमो नमः